व्याख्यारसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागधीशः दोर्भिर्युक्तः चतुर्भिर्स्फटिकमणिमयीमक्षमाला दधाना हस्ते नैकेन पद्मं सितमपि शुकं पुस्तकं चापरेण भासा कुन्देन्दुशङ्खस्फटिकमणिनिभा भासमाना समाना सा मे वाग्देवतेयं विलसतु वदने सर्वदा सुप्रसन्ना। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेपि विद्वांसः समेपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते। अतीतदिने हलन्ताच्च इति सूत्रं यावत् महाभाष्य व्याख्यानं संजातम्। अद्य लिङ्सिचावात्ने पदेषु इत्यस्मात् तत्र महाभाष्य व्याख्यानं प्रवर्तते। जगमिव जघनिव इत्यादि स्थलेषु अत्र कित् यद् वर्तते असंयोगाल्लिट् कित् इति सूत्रेण तच्च आतिदेशिकं कित्वं वर्तते, न तु तत्र औपदेशिकं कित्वम्। अतः तस्य निषेधः न भवितुमर्हति। अतएव अत्र औपदेशिकस्य कित्वस्य प्रतिषेधः नादेशिक इति ज्ञापकं भवति। इको झल् इत्यत्र झल्ग्रहणं ज्ञापयति। कथं ज्ञापयति? झल्ग्रहणस्य एतत् प्रयोजनं झलादौ यथा स्यात्, अर्थात् झलादि एव कित्वं भवेत्। इयमाभूत् शिशायिषत, तो शिशायि तत्र यः सन् तत्र झलादिः नास्ति, यतः अत्र न भविष्यति। यदि च अत्र आतिदेशिकस्यापि कित्वस्य प्रतिषेधः स्यात् तर्हि झल् ग्रहणम् अनर्थकं स्यात्। अस्तु अत्र कित्वं न षेड् इति प्रतिषेधः भविष्यति, अर्थात् भवतूनां कित्वं न षेड् इति प्रतिषेधः भविष्यति। पश्यति तु आचार्यः औपदेशिकस्य कित्वस्य प्रतिषेधः भवति, नातिदेशिकस्य। एतदर्थम् अत्र झल् ग्रहणं कृतं वर्तते। एवं रूपेण तत्र समाधानं भगवता भाष्यकारेण दत्तम्। एतस्मिन् विषये पुनः अपि तत्र विचारः भवति। नैतदस्ति ज्ञापकम्, एतद् ज्ञापकं न भवतु। यतोहि तत्र झल् ग्रहणम् उत्तरसूत्रेषु अनुवृत्त्यर्थं स्यात्। तर्हि उत्तरसूत्रानुवृत्तौ सत्यां झल् ग्रहणस्य व्यर्थता न स्यात्। व्यर्थताभावे तत्र ज्ञापनं न स्यात्। तर्हि कथं ज्ञापकं भवितुमर्हति? उत्तरार्थम् एतस्य अस्थागोरिच्च इत्यत्र झलादौ एव इत्थं स्यादर्थं तत्र झल् ग्रहणं चरितार्थं भवति। यथा अत्र उपास्थायिषाताम् उपास्थायिषद इत्यत्र अत्र उच्यते तस्मिन् विषये इत्थं कित् संनियोगेन कित्वसंनियोगेन इत्थम् इच्यते। अर्थात् स्थागोरिच्च इति सूत्रं यत् वर्तते, यस्य व्याख्यानं भवद्भिः श्रुतमेव, तत्र इत्थस्य विधानं कित् संनियोगेन भवति। अर्थात् इत्थम् अभवति कित्वम् अभवति, तो कित्व संयोगेन इत्थं विधानं भवति। तेन चेत् कित्वस्य निषेधः स्यात् तर्हि इत्थस्यापि निषेधः स्यात्। असति कित्वे इत्थं न भविष्यति। अतः उभौ अपि तत्र भवतः रेण तुल्यं सुधीवनि, यथा सुधीवरी सुपीवरी इति भवति।
अत्र सुपूर्वकधा धातोः वा धातुः अत्र तत्र क्वनि प्रत्यय सति सुधीवन सुपीवन इति भवति। स्त्रीत्वविवक्षां बनोरच इति सूत्रेण नकारस्य रेफे तत्र नीपि प्रत्यय तत्र सुधीवरी सुधीवनि इति भवति। अत्र यथा सुधीवा सुपितृगीप संयोगेन अत्र रेफा उच्यमानः तत्र असतिङ्गीप न भवति। चेतर्गीप न भवति तर्हि रेफो न भवति। तथैव अत्र कित्वं न स्यात् तर्हि इत्त्वमपि न स्यात्। एवम् अर्थं तत्र आवश्यकं वर्तते। अथवा अस्तु अत्र इत्त्वं कारूप सिद्धि स्यात्। बहुतनाम् अत्र इत्त्वं भवेन्नाम तत्र रूप सिद्धि क्या स्यात्? अर्थात् इत्त्वं चेत् भवति कित्त्वं न भवति तर्हि कारूप सिद्धि स्यात्। तदा उच्यते वृद्धौ कृतायाम् आयादेशः भविष्यति। अर्थात् वृद्धौ सत्याम् अत्र आयादेशः भविष्यति तर्हि च रूपस्य सिद्धिः स्यात्। तर्हि अर्थ किमर्थं तत्र वर्तते? तत्र त्वाग्रहणम् इति प्रश्नः अत्र पुनः जागर्ति। भाष्यकारः पुनः अत्र अन्यत् प्रयोजनं प्रस्तौति। वस्वर्थं तर्हि त्वाग्रहणं कर्तव्यम्। वस्वर्थं नाम क्वसुचित् प्रत्यय विषये कित्वनिषेधः न स्यात् एतदर्थम् अत्र त्वाग्रहणं कृतं वर्तते। क्वसु प्रत्ययः भवति तत्रापि कित्वं वर्तते, औपदेशिकं कित्वं, तस्य निषेधः न स्यात्। अर्थात् त्वा प्रत्यय विषये भी एतत् सूत्रस्य प्रवृत्तिः स्यात्, अन्य प्रत्यय विषये न स्यात्। इत्यर्थं तत्र त्वाग्रहणं कृतं वर्तते। तत्रापि प्रश्नः भवति चेत् तत्र कित्वस्य निषेधः स्यात् तर्हि कः दोषः? उच्यते पपिवान् तस्तिवान् किति आकारलोपः न स्यात्। अर्थात् चेत् अत्र इत्थं न क्रियते तर्हि पपिवान् तस्तिवान् इत्यत्र आतोलिपिचित्र आकारलोपः न स्यात्। तत्रापि उच्यते तत्र कित्व निषेधेपि तत्र आकारलोपः भविष्यति। कथम्? इति इत्येव भविष्यति। अर्थात् अत्र इडागमः वर्तते, इति परे तत्र आकारलोपः स्यादेव, न दोषः। तर्हि पुनः उच्यते अत्र कित्वस्य निषेधः भवति चेत् यथा गम धातुः हन धातुः। गम धातोः क्वसु प्रत्यये कृते, हन धातोः क्वसु प्रत्यये कृते तत्र गमनजसां लोपः किञ्चित् इति सूत्रेण उपधाभूतस्य अकारस्य लोपः भवति कित् परे। कित् परे अत्र कित्वस्य निषेधात् अत्र कथं तत्र उपधालोपः स्यात्? अत्रोच्यते किदतिदेशात् अस्त्रतौपदेशिकस्य कित्वस्य प्रतिषेधः आतिदेशिकम् अत्र कित्वं भविष्यति। अर्थात् औपदेशिकस्य कित्व निषेधेपि यतोहि यत्र कोसु प्रत्ययस्य लिट्वद् भावः भवति तो संयोगा कित् इत्यनेन किद्वद् भावः स्यात्। तो किद्वद् भावात् अत्र किति परे उपधालोपः स्यात् तर्हि न कश्चन दोषः इति वक्तुं शक्यते। तत्रोच्यते यत्र तर्हि प्रतिषिध्यते अंजेः आजीवान् इत्यत्र। आजीवान् इत्यस्य सिद्धिः न स्यात्। अत्र हि नलोपे कृते द्विर्वचने एकादेशे वश्वित्काध्यासाम् इत्यत्र ईडागमः स्यात्। तत्र कित्व प्रतिषेधात् नलोप निवृत्तौ द्विहल्त्वात् अत्र नुटि सति एकास्त्वाभावात् इण्निवृत्तौ नलोपादीनाम् इत्यादि चक्रकापत्तिः दोषः स्यात्। चक्रकेषु च इष्टा व्यवस्था न भवितुमेति कृत्वा अत्र कित्व विधान अक्त्वा ग्रहणम् आवश्यकं भवति इति भाष्यकारः समाहितवान्। अत्र पुनः उच्यते भवतु नाम क्वसुच प्रत्यय विषये दोषः भवद्भिः दत्तः, किन्तु क्वसुच प्रत्ययः तु लोके न प्रयुज्यते, छन्दसि एव तस्य प्रयोगः भवति। तर्हि
तस्य वारणार्थमपि युक्त्वाग्रहणम् आवश्यकं नास्ति। एवं तर्हि छन्दसा कोषु लिट् च छन्दस्सार्धातुकम् अपि भवति, तत्र सार्धातुकम् अपिन् गिद्वद् भवति इति कृत्वा उबधा लोपः भविष्यति एवं रूपेण समाधानं दत्तम्। अर्थात् तत्र लिड्वद् भावः भवति तो सार्धातुम् अपि सार्धातुकं गिद्वत् स्यात् इति रीत्या अत्र गित्वद् भावात् अत्र ङिति परे उबधा लोपः भविष्यति आजीवान् इत्यादि स्थले, तत्र न दोषः एवं रूपेण कश्चन विचारः अत्र दत्तः। तस्मिन् विषये भाष्यकारः तत्र पुनः प्रस्तौति गृहीतिः इदं तर्हि प्रयोजनं इह मा भूत् निगृहीतिः उपसनिहितिः निकुचितिः। अत्र स्त्रियाम् इक्तिन् इत्यस्य अधिकारे अत्र अयं विचारः प्रवर्तते। तत्र हि अत्र यदा निपूर्वक ग्रह धातोः एवमेव निपूर्वक तत्र स्नेह धातोः कुछ धातोः यदा तीन प्रत्ययः भवति तत्र किद्वद् भावात् अत्र संप्रसारणादि कार्ये कृते सति ती तु त्रेष्व ग्रहादीनाम् इति वाच्यम् इति सूत्रेण दीर्घे सति निगृहीतिः निस्निहितिः निकुचितिः इत्यादि रूपाणां सिद्धिर्भवति। अत्र ईडागमस्य दीर्घः भवति। अत्र किद्वद् भावस्य निषेधः न स्यात् एतदर्थम् अत्र त्वाग्रहणम् आवश्यकं वर्तते। अत्र प्रश्नः भवति तत्तर्हि त्वाग्रहणं कर्तव्यम्, अर्थात् त्वाग्रहणस्य आवश्यकता पूर्णरूपेण निष्पादिता, तर्हि त्वाग्रहणस्य ग्रहणं कर्तव्यम्। भाष्यकारः वदति न कर्तव्यम्, अर्थात् तस्य प्रत्याख्यानं वदति। त्वाच विग्रहात् उपरिष्टात् योग विभागः करिष्यते। न सेड अक्त्वा न सेड निष्ठा शींग श्वीदि मृदि क्षुदि धृषः मृषस्तितीक्षायाम् उबधाद् भावादिकरणोरन्यतरस्यां पुंगश्च निष्ठा शेड कित न भवति एवं रूपेण तत्र अनन्तरम् अक्त्वाच सेट किन्न भवति एवं रूपेण तत्र यदा योग विभागः क्रियते तर्हि अत्र नत्वा सेट् इत्यर्थग्रहणस्य आवश्यकता न भवति। अत्र विचारः भवति किम् अनया रीत्या त्वाग्रहणस्य प्रत्याख्यानं भवति वा? यद्यपि योग विभागस्य एवं भूते योग विभागे स्वीकारे तथा भवितुमर्हति, किन्तु अत्र तथा भूतानां सूत्राणां विग्रहेण तथा व्यवस्थया अत्र योग विभागः तादृश उचितः नास्ति। फलतः सरल रीत्या परिज्ञानाय यादृशं सूत्रं वर्तते नक्त्वा सेट् तथैव सूत्रस्य विधानम् उचितं प्रतीयते इति समाधानं वक्तुं शक्यते। इत्थम् अत्र श्लोकवार्तिकद्वयेन नक्त्वा सेट् इति सूत्रस्य सम्यक् व्याख्यानं भगवता भाष्यकारेण विहितम्। अग्रे सूत्रं वर्तते उदुपधाभावादिकरणोरन्यतरस्याम्। अत्र उदुपधात् भावादिकरणो अन्यत्रापि विकल्पेन तत्र कित्व विधानं बाधितं भवति। प्रश्नः भवति भगवता भाष्यकारेण एतस्य सूत्रस्य कः अर्थः पूर्वं तत्र ज्ञातव्यं वर्तते। तत्र उच्यते एतस्य सूत्रस्य तात्पर्यं
अत्र उदुपधातोः परः भावे आदि कर्मणि च वर्तमानः निष्ठा प्रत्ययः सेट् निष्ठा प्रत्ययः विकल्पेन किद् न भवति। तो अत्र उच्यते इह कसमान् न भवति गुदितः गुदितवान् अर्थात् तत्रापि किद्वत् भावात् गुण निषेधः न स्यात् तर्हि अत्र गोदितः गोदितवान् इति स्यात्। तदा उच्यते उद्बुधा शपः शप विकरणेभ्यः इष्यते उदुब्धाति अर्थात यत्र शप विकरणं भवति तत्र तु शप विकरणः नास्ति अतः अत्र दोषः न वर्तते। इत्थम् अल्पः एव विचारः एतस्मिन् सूत्रे समागतः। अग्रे पुंगः क्त्वा च इति सूत्रं वर्तते व्याख्यानाय। यतो हि तदर्थं समयः अधिकः अपेक्षते इति कृत्वा अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारतम्।